వెల్కమ్ టు ఈపీజీ పాఠశాల. ఈపీజీ పాఠశాలాయాः कृते स्वागतं वदामः सर्वेभ्यः. अस्मन्नाम जे रामकृष्णः इति तिरुपतिराष्ट्रीयसंस्कृतविद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि. सम्प्रति महाभाष्यस्य नवाह्निके प्रथमाह्निके विद्यमानस्य वर्णसमाम्नायस्य आवश्यकता इत्येनम् अंशमाश्रित्य पाठः प्रवर्तते. अस्य पाठस्य मुख्यांशाः भवन्ति यथा वर्णोपदेशविषयकः आक्षेपः, वृत्तिसमवायार्थः वर्णानाम् उपदेशः, अनुबन्धकरणार्थः वर्णानाम् उपदेशः, इष्टबुद्ध्यर्थः वर्णानाम् उपदेशः इत्येवं त्रीणि समाधानानि. तत्र वर्णानाम् इष्टबुद्ध्यर्थत्वे आक्षेपः, तस्य आक्षेपस्य समाधानं, तत्र पुनः एकदेशिनः समाधानं, परमसिद्धान्तः इत्येते अंशाः प्रमुखतया अस्मिन् पाठे विचार्यन्ते. स्लैड् 2. साधुशब्दानाम् अन्वाख्यानमेव व्याकरणशास्त्रस्य परमं लक्ष्यम्. व्याकरणशास्त्रस्य उपयोगः कः इत्युक्ते केवलं साधुशब्दानाम् अन्वाख्यानम्. अस्मिन् प्रसङ्गे किं नाम साधुत्वम् इत्यंशः पाठे निरूपयिष्यते. एवं स्थिते भगवता पाणिनिना विरचितायाः अष्टाध्याय्याः मूलं माहेश्वरसूत्राणि. तेषु माहेश्वरसूत्रेषु ऐवुणु इत्यादिषु अकारादयः वर्णाः केवलम् उपदिष्टाः. अनेन वर्णोपदेशेन न कस्यचित् शब्दस्य साधुत्वं बोध्यते. अतः तेषाम् उपदेशविषये भाष्ये शङ्का विहिता. पूर्वमुक्तं व्याकरणशास्त्रस्य परमं लक्ष्यं किम् इत्युक्ते शब्दानां साधुत्वबोधनं. माहेश्वरसूत्रेषु ऐवुण्इत्यादिषु केवलं वर्णानाम् उपदेशः कृतः. एतैः वर्णैः न कस्यचित् शब्दस्य साधुत्वं बोध्यते. अतः तेषां वर्णानाम् उपदेशस्य का आवश्यकता इति शङ्का विहिता. तत्र वर्णोपदेशस्य त्रीणि प्रयोजनानि उक्तानि. यथा आद्यं प्रयोजनं वृत्तिसमवायार्थः वर्णानाम् उपदेशः, द्वितीयं प्रयोजनम् अनुबन्धकरणार्थः वर्णानाम् उपदेशः, तृतीयं प्रयोजनम् इष्टबुद्ध्यर्थश्च वर्णानाम् उपदेशः इति त्रीणि प्रयोजनानि तत्र प्रोक्तानि. तत्र तृतीयस्मिन् प्रयोजने कृतः यः आक्षेपः, तस्य आक्षेपस्य समाधानपूर्वकं सिद्धान्तः अत्र प्रतिपादयिष्यते. माहेश्वरसूत्राणि नाम महेश्वरात् आगतानि सूत्राणि. महेश्वरशब्दात् तत आगतः इति सूत्रेण अण् प्रत्यये कृते आदिवृद्धौ च माहेश्वराणि. चतुर्दश सूत्राणि यथा ऐवुण्, ऋलुक्, एवोङ्, ऐयौच्, हयवरट्, लण्, यमगणनं, झभै, घडधश्,
जबगडदश कप चटत चटतौ कपै शशसर हल इति माहेश्वर सूत्राणि चतुर्दश सन्ति। इमानि सूत्राणि महेश्वराद् आगतानि इत्यत्र प्रमाणं प्रसिद्धमेव। यथा नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शोसूत्रजालम् इति। पूर्वोक्तया रीत्या व्याकरणशास्त्रस्य मुख्यम् उद्देश्यं भवति साधुशब्दोपदेशः। यथा इको यणचि इति सूत्रमस्ति। इकः इत्युक्ते ई ऊरुलु इति वर्णानां स्थाने यण् नाम यवरलाः आदेशाः भवन्ति अचि परे। यथा सुधी उपास्यः इत्यत्र उकारः अच् परः अस्ति, ईकारः सुधी इत्यत्र अन्ते वर्तते। तस्य ईकारस्य स्थाने इको यणचि इति सूत्रेण यणादेशे यकारे शुद्ध्युपास्यः। अतः इको यणचि इति सूत्रं किम् अस्मान् उपदिशति इत्युक्ते शुद्ध्युपास्यः इति रूपं साधु भवति इत्येवं बोधयति इदं सूत्रम्। अतः वर्णोपदेशस्य अवसरः नास्ति। कुतः इत्युक्ते आयि ऊरुलु इत्येवमाद्याः ये वर्णाः सन्ति ते तु लोकतः एव सिद्धाः। लोकतः सिद्धाः इत्युक्ते मातृकापाठादेव सिद्धाः इत्यर्थः। अस्मिन् प्रसङ्गे किं नाम साधुत्वम् इति किञ्चित् विचारयामः। तत्र साधुत्वलक्षणं प्रोक्तं। यथा अनपभ्रष्टतानादिर्यद्वाभ्युदयहेतुता व्याक्रिया व्यञ्जनीया वा जातिः कापि यः साधुता इति। नाम साधुत्वस्य चत्वारि लक्षणानि प्रोक्तानि। कथम् इत्युक्ते आद्यम् अनपभ्रष्टता इति। शक्तिवैकल्यादिप्रयुक्तम् अन्यथोच्चारणम् अपभ्रष्टता। अपभ्रष्टतानम् अपभ्रंशत्वम् इत्यर्थः। अपभ्रंशाः कुतः यान्ति इत्युक्ते शक्तिवैकल्यकारणेन, कदाचित् प्रमादेन, कदाचित् अनवधानतया इति पूर्वस्मिन् पाठे अस्माभिः इदमधीतम्। अतः शक्तिवैकल्यादिप्रयुक्तम् अन्यथोच्चारणं नाम यथा शास्त्र प्रक्रियानुसारेण उच्चारणीयं तद्भिन्नतया उच्चारणं भवति चेत् तदेव अपभ्रष्टता। तदभावः तादृश अपभ्रष्टता अपभ्रंशत्वं यत्र नास्ति अनपभ्रष्टता इति सैव साधुता। इत्युक्ते अपभ्रंशानाम् अभावः यत्र भवति तत् साधुता इत्येकं लक्षणम्। अथवा अनादिता साधुता। नाम पूर्वमुक्तं सिद्धे शब्दार्थ संबंधे इति। नाम येषां शब्दानाम् आदिः इति नास्ति। नाम प्रथमतः आरभ्य नित्यत्वेन भवन्ति ते ये शब्दाः तत्र तेषु शब्देषु साधुता इति। अस्मिन् श्लोके अनपभ्रष्टता, अभ्युदयहेतुता, व्याक्रिया व्यञ्जनीया इत्येवं सर्वत्रापि भावप्रधानतया तलन्तः तत्र प्रयुक्तः अस्ति। प्रकृते तु अनादिः इत्यत्र तु वस्तुतः अत्रापि अनादिता इति वक्तव्यं, किन्तु भावप्रधानोऽयं निर्देशः इति। यथा द्वेकयोर्द्विवचनैकवचने इति भगवतः पाणिनेः सूत्रम्। सूत्रे द्विशब्दः श्रूयते, एकशब्दः श्रूयते।
सूत्रार्थकथनवेलायान्तु द्वित्व एकत्वयोः एते स्तः नाम सूत्रे श्रूयमाणः द्विशब्दः द्वित्वपरः सूत्रे श्रूयमाणः एकशब्दः एकत्वपरः नाम तत्र भावार्थकस्य त्वप्रत्ययस्य तल्प्रत्ययस्य वा अभावेपि भावः तत्र यथा निर्दिश्यते तद्वत् अस्मिन्नपि श्लोके अनादिः इत्युक्ते अनादिता इति भावप्रधानोऽयं निर्देशः एतावत् किं जातं किं नाम साधुत्वम् इत्युक्ते अनादिता साधुता अथवा अभ्युदय योग्यता साधुता येषां शब्दानां प्रयोगेण प्रयोक्तॄणाम् अभ्युदयः भवति तादृश अभ्युदय योग्यता अस्ति इति हेतोः तेषां शब्दानां साधुत्वम् इति व्यवहारः चतुर्थम् अथवा रत्र तत्त्ववत् व्याकरणशास्त्रपरिशीलनशालिभिः गम्यः जातिविशेषः साधुता इदं लक्षणम् अतीव रमणीयं यथा रत्र तत्त्वज्ञाः ये भवन्ति ते एकैकं रत्रं परिशील्य इदं रत्रं साधु भवति इदं रत्रं समीचीनं भवति इदं तु रत्नं न समीचीनम् इति यथा ते तत्र निर्णेष्यन्ति तद्वत् व्याकरणशास्त्रपरिशीलनशालिनः ये भवन्ति वैयाकरणाः तैः गम्यः जातिविशेषः साधुता इत्युच्यते इति एतावता अनपभ्रष्टता वा अनादिता वा अभ्युदय हेतुता वा व्याक्रिया व्यञ्जनीया वा या जातिविशेषः इति तत् साधुत्वम् इति अनया रीत्या परिशीलने वर्णसमाम्नायेन कस्यापि शब्दस्य साधुत्व अबोधनात् का वा आवश्यकता वर्णसमाम्नायस्य इति शङ्का समुदेति तदानीं भगवता भाष्यकृता वर्णसमाम्नायस्य प्रयोजनमुक्तं कथम् इत्युक्ते वृत्तिसमवायार्थः वर्णानामुपदेशः कर्तव्यः इति वर्णानाम् उपदेशः किमर्थः इत्युक्ते वृत्तिसमवायार्थः किमिदं वृत्तिसमवायः इति नाम वृत्तिसमवायः इति भवता प्रयुक्तं कोऽर्थः इत्युक्ते वृत्तये समवायः वृत्तिसमवायः चतुर्थी तत्पुरुषः वृत्त्यर्थः समवायो वा वृत्तिसमवायः वृत्तिप्रयोजनो वा समवायः वृत्तिसमवायः इत्येवं वृत्तिसमवायः इति शब्दे त्रेधा विग्रहः प्रोक्तः सत्यं वृत्तिर्नाम किं यतोहि लोके वृत्तिशब्दस्य अनेके अर्थाः सन्ति प्रकृते नाम यथा शक्तिः लक्षणा व्यञ्जना इति वृत्तिः एवं व्याकरणशास्त्रे पञ्चवृत्तयः इत्युक्ते कृत् तद्धित समास एकशेष सनाद्यन्त धातुवृत्त इति पञ्चवृत्तयः इति एवं वृत्तिर्नाम सूत्रार्थः इति इत्येवं रीत्या सन्ति वृत्तिर्नाम व्यापारः इति सन्ति नानार्थः प्रकृते वृत्तिसमवायार्थः इत्यत्र वृत्तिशब्दार्थः कः इत्युक्ते शास्त्रप्रवृत्तिः वृत्तिः नाम शास्त्रप्रवृत्तिः सत्यम् अनन्तरं वृत्तिसमवायः इत्यस्मिन् पदे समवायः इति शब्दः अस्ति अथ कः समवायः इत्युक्ते वर्णानाम् आनुपूर्व्येण सन्निवेशः नाम कञ्चन क्रमम् आश्रित्य यत्र पाठः भवति तस्य समवायः एतावता वृत्तिसमवायो नाम किम् इत्युक्ते शास्त्रप्रवृत्त्यर्थः वर्णानाम् आनुपूर्व्येण सन्निवेशः वृत्तिसमवायः इति अनन्तरं वृत्तिसमवायार्थ वर्णानाम् उपदेशः कर्तव्यः उपदेशो नाम अथ कः उपदेशः इत्युक्ते उच्चारणम्
यथा उपदेशे अजरानकसूत्रे इदमुक्तम् उपदेश इति शब्दः उच्चारणार्थकः इति। वर्णानाम् आनुपूर्वेण सन्निवेशः एतावता शास्त्रप्रवृत्तये वर्णानाम् आनुपूर्वेण सन्निवेशाख्यः यः उच्चारणविशेषः वर्तते तद्भवति वृत्तिसमवायार्थः वर्णानाम् उपदेशः। एतावता वृत्तिः नाम शास्त्रप्रवृत्तिः तदुपयोगी समवायः वर्णगतः क्रमविशेषः सः नाम शास्त्रप्रवृत्ति उपयोगी वर्णगतः यः क्रमविशेषः बोध्यत्वेन अर्थः नाम प्रयोजनं यस्य सः वृत्तिसमवायार्थः। एतावत् अत्र अर्थशब्दः प्रयोजनवादी। अत्र त्रेधा विग्रहः प्रदर्शितः तस्य प्रयोजनं विचार्यते। आदौ वृत्तये नाम लाघवेन शास्त्रप्रवृत्तये वृत्तिर्नाम शास्त्रप्रवृत्तिः इत्युक्तं तत्रापि कीदृशं स्वीक्रियते इत्युक्ते लाघवेन शास्त्रप्रवृत्तिरूपं स्वीक्रियते। तथा च वृत्तये नाम लाघवेन शास्त्रप्रवृत्तये समवायः न वर्णानाम् आनुपूर्वेण सन्निवेशः। अत एव अजादिप्रत्याहारसिद्धिः इको यणचि इत्यादौ अच् प्रत्याहारः इक् प्रत्याहारः यण् प्रत्याहारः इति एकस्मिन्नेव सूत्रे त्रयः प्रत्याहाराः सन्ति। तेन लाघवेन शास्त्रे प्रवृत्तिर्भवति। यदि एवं रीत्या इको यणचि इत्यादौ प्रत्याहारज्ञानं नास्ति चेत् इको यणचि सूत्रस्य स्थाने एवं सूत्रं वक्तव्यं भवति। कथम् इत्युक्ते इ ऊरुलु वर्णानाम् ऐ ऊरुलु एवो ऐयौ इत्येतेषु वर्णेषु परेषु यवरलाः इत्येवं रीत्या सूत्रं प्रणेयं भवति। तच्च गुरु भवति गुरुभूतं भवति। अतः गुरुभूतस्य तस्य उच्चारणस्य अपेक्षया इको यणचि इत्युक्ते लघुभूतं भवति इति हेतोः लाघवेन तत्र शास्त्रप्रवृत्तिर्भवति इति। वृत्तये समवायः वृत्तिसमवायः इति आद्यस्य विग्रहस्य प्रयोजनं। द्वितीयः विग्रहः वर्तते वृत्त्यर्थः समवायः वृत्तिसमवायः इति। वृत्त्यर्थः समवायः इत्यत्र वृत्तिः नाम साधुत्वोपयोगि शास्त्रप्रवृत्त्यनुकूलसमवायः। यथा इ ऊरुलु या वाराल इत्येवं क्रमेण सन्निवेशात् इग्यणसम्प्रसारणम् इत्यत्र यथासङ्ख्यसूत्रस्य प्रवृत्तिः नाम इग्यणः सम्प्रसारणं यणः स्थाने यः इक् भवति तस्य सम्प्रसारणसंज्ञा इत्युक्ते यणः इत्युक्ते यावाराल तेषां स्थाने यथाक्रमं यकारस्य स्थाने इकारः वकारस्य उकारः रेफस्य ऋकारः लकारस्य लुकारः इत्येवं यथासङ्ख्यसूत्रस्य प्रवृत्तिः अत्र स्वीक्रियते। यदि वर्णसमाम्नायः नास्ति चेत् यथासङ्ख्यसूत्रस्य प्रवृत्तिः अत्र न स्यात्। तथा च एतादृशं प्रयोजनं न सिद्ध्येत्। अतः वृत्त्यर्थः समवायः वृत्तिसमवायः इति द्वितीयविग्रहस्य आवश्यकता। तृतीयः विग्रहः वृत्तिप्रयोजनः समवायः वृत्तिसमवायः इति। अस्य प्रयोजनं यथा वर्णसमाम्नायः अस्ति इत्येव हेतोः नाम ऐवण् रूल् इत्यादीनां वर्णानाम् उपदेशः अस्ति इति हेतोरेव नकारादीनाम् इत्संज्ञा ऐवण् सूत्रे हलन्त्यमिति सूत्रे नकारस्य इत्संज्ञा एवं अच् इत्यत्र चकारस्य इत्संज्ञा तेन प्रत्याहारसिद्धिः। कथम् आदिरन्तेन सहित अन्तेन इता सहितादिः मध्यगानां स्वस्य संज्ञा स्यात् इत्येवं रीत्या
माहेश्वरसूत्राणां सत्वादेव तेषु तेषु सूत्रेषु विद्यमानानाम् अन्त्यानां नकारादीनाम् इत्संज्ञ तया इत्संज्ञया आदरन्तेन सहित प्रत्याहार सिद्धिः तेन च प्रत्याहार ज्ञानेन ढ्रलोपे पूर्वस्य दीर्घोणः इत्यादीनां सूत्राणां प्रवृत्तिः भवति। प्रकृते भाष्ये उच्चारणं नाम किम् इत्युक्ते ढक्कानिनादेन अभिव्यक्तिः। पूर्वमुक्तम् उपदेशहनम् उच्चारणम् इति। नाम भगवता शिवेन उच्चारणं नाम मुखेन उच्चारणं न कृतम् ऐवण् इत्यादीनां। किं तर्हि ढक्कानिनादेन अत्र अभिव्यक्तिरेव उच्चारणम् इति। अनन्तरम् एतावता वृत्तिसमवायार्थः वर्णानाम् उपदेशः इत्यस्य वर्णनं कृतम्। तत्र त्रिविधः विग्रहोऽपि प्रदर्शितः। तादृशस्य त्रिविधस्य विग्रहस्य प्रयोजनान्यपि सुष्ठु वर्णितानि। द्वितीयं प्रयोजनं भवति वर्णसमाम्नायस्य अनुबन्धकरणार्थश्च वर्णानाम् उपदेशः कर्तव्यः। अनुबन्धान् आसङ्क्ष्यामि इति न हि अनुपदिश्य वर्णान् अनुबन्धाः शक्याः आसङ्क्तुम् स एष वर्णानाम् उपदेशः वृत्तिसमवायार्थश्च अनुबन्धकरणार्थश्च। वृत्तिसमवायश्च अनुबन्धकरणञ्च प्रत्याहारार्थं प्रत्याहारो वृत्त्यर्थः इति। नाम अनुबन्धकरणार्थः वर्णानाम् उपदेशः कर्तव्यः इति। अनुबन्धाः नाम इत्संज्ञकवर्णाः। यथा चतुर्दशसु माहेश्वरसूत्रेषु प्रतिसूत्रम् अन्त्यः यः वर्णः भवति तस्य इत्संज्ञा भवति। नाम अनुबन्ध अत्र प्रयोजनम्। अनुबन्धकरणार्थश्च नाम इत्संज्ञा अत्र सिद्ध्यति तदर्थमपि न हि अनुपदिश्य वर्णान् नाम वर्णोपदेशः नास्ति चेत् अनुबन्धाः ग्रहीतुं न शक्याः। अतः वर्णानाम् उपदेशः प्रयोजनद्वयसिद्ध्यर्थः। कथं? वृत्तिसमवायार्थश्च अनुबन्धकरणार्थश्च। वृत्तिसमवायः किमर्थः पुनः अनुबन्धकरणञ्च किमर्थम् एतदुभयं किमर्थम् इत्युक्ते प्रत्याहारार्थम्। एतदुभयमपि प्रत्याहारार्थं। प्रत्याहारः वृत्त्यर्थः। वृत्त्यर्थः नाम लाघवेन शास्त्रप्रवृत्त्यर्थः इति। अत्र अनुबन्धानां करणं नाम बोधनम् इत्यर्थः। अनुबन्धकरणम् अर्थः नाम प्रयोजनं यस्य सः अनुबन्धकरणार्थः। अत्र अन्यपदार्थः वर्णानाम् उपदेशः नाम वर्णानाम् उपदेश अनुबन्धकरणार्थः। अनुबन्ध इत्यत्र अनु इति शब्दः अप्रधानवाची। अनुः इत्युक्ते अप्रधानः इत्यर्थः। बन्धधातुः उच्चारणार्थकः। आचार्यकृत अप्रधानीभूतोच्चारणविषयः इत्यर्थः। एतावता अनुबन्धः नाम कः अर्थः सम्पन्नः? अप्रधानीभूतोच्चारणविषयत्वम्। इदं केन कृतम् इत्युक्ते आचार्येण कृतम् इति। अत्र कश्चन विशेषः अस्ति। ऐवुण् इत्यादीनि यानि माहेश्वरसूत्राणि चतुर्दश सन्ति तत्र अन्ते ये वर्णाः नाम प्रतिसूत्रम् ऐवुणु इत्यत्र नकारः उरुळुक् इत्यत्र ककारः एवम् इत्यत्र ङकारः अन्ते नाम इत्संज्ञकाः ये चतुर्दश वर्णाः सन्ति एते वर्णास्तु आचार्यकृताः इत्युक्ते पाणिनिकृताः इत्यर्थः। ऐवु ऋलु एवो नाम अनुबन्धरहिताः एव महेश्वरात् आगताः। अनुबन्धास्तु पाणिनिना कृताः इति प्रसङ्गात् अत्र उक्तम्। अत्र अनुबन्धाः इत्युक्ते भवतु माहेश्वरसूत्रेषु अनुबन्धः नाम नाकाङा इत्यादयः। इदानीं सोजसोमटि इत्यादि सूत्रे जस् प्रत्ययः शस् प्रत्ययः क्तक्तौ तु निष्ठ इत्यत्र क्तप् प्रत्ययः
इत्येवमादिषु श्रूयमाणः ये जकारादयः तेषामपि अनुबन्धः इति व्यवहारः। एतेषाम् अप्रधानत्वादेव पूर्वं पश्यन्तु अनुबन्धानाम् अप्रधानवाचि इत्युक्तनो प्राधान्यं नास्ति। अत एव सर्वेषामपि अनुबन्धवर्णानाम् इत्संज्ञाद्वारा लोपः भवति। अनुबन्धवर्णाः ये ये सन्ति कुत्रापि तेषां श्रवणं न भवति। पूर्वोक्तया रीत्या अनुबन्धकरणार्थस्य वर्णानोपदेशः वृत्त्यर्थः लाघवेन शास्त्रप्रवृत्त्यर्थः। एवञ्च प्रत्याहारद्वारा समवायस्य वृत्त्यर्थता सिद्ध्यति। तृतीयं प्रयोजनमुक्तं नाम माहेश्वरसूत्राणां यानि त्रीणि प्रयोजनानि प्रोक्तानि तत्र अन्त्यमिदम् इष्टबुद्ध्यर्थश्च वर्णानामुपदेशः इष्टान् वर्णान् बोत्स्यामहे इति न हि अनुपदिश्य वर्णान् इष्टाः वर्णाः शक्याः विज्ञातुम्। वर्णानोपदेशः इष्टवर्णबुद्ध्यर्थः। इष्टवर्णबुद्ध्यर्थः इत्युक्ते लोके वर्णानां यः क्रमः अस्ति नाम मातृका पाठे वर्णानां यः क्रमः अस्ति सः क्रमः अत्र नास्ति। यथा लोके क ख ग घ ङ इत्यां रीत्या क्रमः अस्ति, अत्र तथा नास्ति। कथमित्युक्ते क च ट त प इति वर्णानां क्रमः। अतः इष्टबुद्ध्यर्थः वर्णानोपदेशः। बोत्स्यामहे इत्युक्ते बोधयिष्यामहे इत्यर्थः। अन्तर्भावितृण्यर्थः इत्युच्यते। वस्तुतः बोत्स्यामहे इत्यत्र निच् नास्ति, निज अभावेपि निज अर्थः वक्तव्यः। यत्र निचः श्रवणं नास्ति किन्तु निजर्थः प्रतीयते प्रेरणारूपो अर्थः तत्र अन्तर्भावितृण्यर्थः इति प्रकृते यथा। सति वर्णोपदेशे कलादिदोषरहिताः वर्णाः गृह्यन्ते। वर्णोपदेशः यदा क्रियते इदमपि प्रयोजनम् अन्यत् प्रयोजनं यथा वर्णेषु कलादिदोषाः सन्ति तत्तु अग्रे आयाति। एतादृशदोषरहिताः ये वर्णाः अत्र स्वीकार्याः इत्येतदर्थं वर्णानोपदेशः कर्तव्यः इति तृतीयमिदं प्रयोजनं। तत्र आद्ये प्रयोजनद्वये कोऽपि आक्षेपः न कृतः, किन्तु नाम वृत्तिसमवायार्थः वर्णानोपदेशः अनुबन्धकरणार्थस्य वर्णानोपदेशः इति यत् प्रयोजनमुक्तं तत्र कोऽपि आक्षेपः न कृतः। तृतीयस्मिन् प्रयोजने इष्टबुद्ध्यर्थस्य वर्णानुपदेशः इति यत् प्रयोजनमुक्तं तत्र कश्चन आक्षेपः क्रियते। कथम् इत्युक्ते इष्टबुद्ध्यर्थश्चेत् उदात्तानुदात्तस्वरितानुनासिकदीर्घप्लुतानामुपदेशः कर्तव्यः एवं गुणाः अपि वर्णाः इष्यन्ते। भोः तृतीयं प्रयोजनं किमुक्तम्? इष्टबुद्ध्यर्थः वर्णानामुपदेशः। तर्हि उदाहरणार्थम् ऐवुण् इत्यत्र अकारः उक्तः। अयम् अकारः उदात्तो वा अनुदात्तो वा स्वरितो वा एक एव भवितुमर्हति। यदि उदात्तत्वेन अयम् उच्चारितः तर्हि अनुदात्तोऽपि अकारः स्वरितोऽपि अकारः उच्चारणीयः भवति। एवम् इकार उकारादीनां सर्वेषां विषयेपि उदात्तः अन्यः अनुदात्तः अन्यः स्वरितः अन्यः अनुनासिकः अन्यः दीर्घः तत्र वक्तव्यः प्लुतः वक्तव्यः। किन्तु ऐवुण्डित्यासूत्रेषु अ इति एक एव वर्णः उच्चारितः सः स्यात् उदात्तो वा अनुदात्तो वा स्वरितो वा एक एव भवितुमर्हति। एकत्वे अन्यद्वयम् उच्चारणीयं तावता नैव सम्पन्नम्। अनुनासिकः उच्चारणीयः, दीर्घः उच्चारणीयः, प्लुतः उच्चारणीयः, तत्सर्वमपि इष्टबुद्ध्यर्थमेव। किन्तु तेषां वर्णानामुपदेशः न क्रियते इति न्यूनता। अत एव उक्तम् एवं गुणाः अपि वर्णाः इष्यन्ते, एतेषामपि तत्र आवश्यकता अस्त्येव इति। अत्र एकश्रुत्या सूत्राणां पाठात् सर्वेषाम् उदात्तादीनाम् उपदेशः कर्तव्यः इत्यर्थः। त्रैस्वर्येण पाठे तु
ఏకస్య ఉచ్చారణాదేవ సిద్ధత్వాత్ ద్వయోః కర్తవ్యత అత్ర ఆయాతి. తత్ర భోః భవతా ఉక్తం ఉదాత్త అనుదాత్త స్వరితానునాసిక దీర్ఘప్లుతానాం ఉపదేశోపి కర్తవ్యః తేపి ఇష్టాః ఇతి, కింటు తేషాం సర్వేషాం ఉపదేశస్య ఆవశ్యకత నాస్తి. ఐవుణ్ ఇత్యత్ర ఏక ఏవ అకారः ఉచ్చార్యతే, ఇకారः ఏక एव उच्चार्यते, उकारोपि एक एव उच्चार्यते. तर्हि एक एव उच्चार्यते चेत् उदात्त अनुदात्त स्वरित दीर्घ प्लुत अनुनासिक इत्यादीनां ग्रहणं कथं सिद्ध्यति इत्युक्ते आकृत्योपदेशात् सिद्धमेतत्. अवर्णाकृतिः उपदिष्टा सर्वम् अवर्णकुलं ग्रहीष्यति, तथा इवर्णाकृतिः तथा उवर्णाकृतिः इति. अस्मिन् भाष्ये आकृतिः नाम जातिः इत्यर्थः. अस्मिन् भाष्ये इत्युक्ते अत्र भाष्यपङ्क्तौ इत्यर्थः. यतोहि आकृतिशब्दः क्वचित् अवयवसंस्थानम् इत्यर्थेऽपि प्रयुक्तः. प्रकृते तु तथा नास्ति. आकृतिर्नाम जातिरेव. जातिनिर्देशे व्यक्तिविशेषनिर्देशस्य नान्तरीयकत्वात् व्यक्त्यन्तरग्रहणे प्रतिबन्धकता न भवत्येव. अतः आ इत्युक्ते केवलं व्यक्तिः अकारः इति एकवर्णः इति नास्माभिः ग्राह्यं. किञ्चर्हि अत्वजात्याक्रान्तः अकारः, इत्वजात्याक्रान्तः इकारः इत्यावरीत्या ग्राह्यम्. एतत् नाम आकृत्योपदेशा सिद्धम् एतत् इत्युक्तम्. एतत् नाम उदात्तादिवर्णग्रहणम्. आकृत्योपदेशादेव इत्युक्ते जातिनिर्देशादेव सिद्धम्. इदं सर्वम् अवर्णकुलं नाम 18 विधं. यथा ह्रस्वादीर्घः प्लुतः उदात्त अनुदात्तः स्वरितः ऋणासिकऋणासिकभेदेन अकारादयः वर्णाः 18 विधात् तत्सर्वं ग्रहीष्यति. नाम 18 विधं भेदं ग्रहीष्यति एक एव अकारः. एवम् इवर्णाकृतिः उवर्णाकृतिश्च. अतः अकारादिषु जातिपक्षस्य आश्रयणेन उदात्तादीनां सिद्धत्वात् अत्र तृतीयस्मिन् प्रयोजने नाम इष्टबुद्ध्यर्थस्य वर्णानोपदेशः इति यत् प्रयोजनं तत्र यः आक्षेपः कृतः सः आक्षेपः जातिपक्षस्य आश्रयणेन वारयितुं शक्यः. तदुपरि आक्षेपः भोः अत्र जातिपक्षस्य आश्रयणेन उदात्त अनुदात्त स्वरित दीर्घ प्लुत अनुनासिक सर्वेषां ग्रहणं सिद्ध्यति इत्युक्तं. तर्हि तेषां ग्रहणम् अस्माकम् इष्टमेव, तेषां सिद्धिर्भवतु, किन्तु आकृत्योपदेशा सिद्धमिति चेत् संवृतादीनां प्रतिषेधः वक्तव्यः. अत्र संवृतादयः इति केचन वर्णदोषाः भवन्ति. तद्दोषयुक्तानामपि वर्णानां ग्रहणं प्राप्नोति. अत्र प्रसङ्गात् संवृतादयः विवर्यन्ते. एते च भवन्ति 16 स्थूलतः. यथा संवृतः नाम सन्ध्यक्षरेषु विवृततमेषु उच्चारणीयेषु संवृतत्वं दोषः. ए ओ ऐ औ इति सन्ध्यक्षराणि. एतेषाम् एकार ऐकार ओकार औकाराणाम् उच्चारणवेलायां विवृततमत्वेन उच्चारणीये सति इति संवृतत्वं तत्र संवृतत्वेन उच्चारणं भवति चेत् सः दोषः संवृताक्षः दोषः. एवं द्वितीयः दोषः कलः नाम स्थानान्तरनिष्पन्नः काकलिकत्वेन प्रसिद्धः. नाम एकैकस्यापि वर्णस्य स्वीयम् एकैकं स्थानं भवति, किन्तु तस्मात् स्थानात् तस्य वर्णस्य उत्पत्तिर्न भवति केषाञ्चित् जनानाम्. अन्यस्मिन् स्थाने तदुच्चारणं भवति चेत् तस्य कलः इति व्यवहारः अस्यैव काकलिकत्वेन प्रसिद्धिः वर्तते. एवं तृतीयः दोषः ध्मातः. श्वासभूयिष्ठतया ह्रस्वोऽपि दीर्घ इव लक्ष्यते. नाम अहम् अस्मि इति वक्तव्यं. तत्र
नाम ह्रस्वस्य अकारस्य उच्चारणवेलायां यावान् श्वासः अपेक्षितः तदपेक्षया अधिकः श्वासः स्वीक्रियते तद्रीत्या उच्चार्यते चेत् ह्रस्वोऽपि दीर्घ इव लक्ष्यते। इह इति वक्तव्य ईह इति उच्यते श्वासस्य भूयिष्ठता। अयं दोषः भवति ध्मातः इति तृतीयः। चतुर्थः दोषः एणीकृतः अविशिष्टः। किमयम् ओकारः अथवा औकारः इति सन्देहः। नाम नौका इति उच्चारणीयं किन्तु सः नौका इत्युच्चारयति। कदाचित् ओघः इति उच्चारणीयम् औघः इति वत् श्रूयते। किमयम् ओकारो वा औकारो वा इति यत्र सन्देहो भवति तत्र एणीकृतः इति दोषः। पञ्चमः दोषः अम्बूकृतः। यः व्यक्तोऽपि अन्तर्मुख इव श्रूयते। नाम केनचित् पुरुषेण वर्णः उच्चार्यते सः व्यक्तः भवति अथापि सुष्ठु न श्रूयते चेत् अम्बूकृतः इति अयं पञ्चमः दोषः। एवं षष्ठः दोषः भवति अर्धकः। दीर्घोऽपि ह्रस्व इव श्रूयते इति। इतः पूर्वम् एकः दोषः उक्तः ह्रस्वोऽपि श्वासभूयिष्ठतया दीर्घ इव श्रूयते। इदानीं तथा नास्ति। श्वासस्य अल्पतया दीर्घोऽपि ह्रस्व इव यत्र श्रूयते तस्य अर्धकः इति व्यवहारः। सप्तमः दोषः ग्रस्तः जिह्वामूले गृहीतः अव्यक्तः इत्यपरे। नाम स्पष्टं वर्णः बहिर्नायादि जिह्वामूले निगृहीतः भवति ग्रस्तः इति। निरस्तः नाम निष्ठुरः किञ्चित् कठिनतया उच्चारणं। प्रगीतः इत्युक्ते सामवदुच्चारितः। अहं ग्रामं गच्छामि इति वक्तव्ये ओहं ग्रामं गच्छामि इत्येवंरीत्या यदुच्चारणं भवति तत्र प्रगीतः इति। उपगीतः नाम समीपवर्णान्तरगीत्यनुरक्तः। नाम यः वर्णः उच्चारणीयः तत् समीपवर्णः यः भवति तस्यैव अत्र आधिक्यं प्रतीयते चेत् उपगीतः स्पष्टं वर्तते। नाम समीपवर्णान्तरगीत्यनुरक्तः इति अयं दशमः दोषः। एवम् एकादशः दोषः क्ष्विण्णः इति। कंपमान इव। नाम केषाञ्चित् जनानाम् उच्चारणवेलायां वर्णाः कंपमानाः इव श्रूयन्ते। उच्चारणं तथा भवति तस्य क्ष्विण्णः इति। एवं रोमशः इत्युक्ते गम्भीरः। अनावश्यकतया यत्र अनायासेन वर्णान् उच्चारणं कर्तुं शक्यते तत् स्थाने गम्भीरतया उच्चारणं भवति चेत् तस्य रोमशः इति वर्णोच्चारणदोषः। द्वादशः इयं दोषः। त्रयोदशः दोषः अवलम्बितः वर्णान्तरसन्निभः इतरवर्णतुल्यः भवति चेत् अवलम्बितः इति। एवं चतुर्दशः दोषः निर्हतः रुक्षः इति अस्यापि व्यवहारः। एवं पञ्चदशः सन्दष्टः वर्धित इव उच्चारितः। नाम यावन्तः मात्राः अपेक्षन्ते ततोपि तत्र अधिकाः मात्राः स्वीक्रियन्ते चेत् सन्दष्टः इति। विकीर्णः वर्णान्तरे प्रसृतः एकोऽपि अनेक निर्भासी इति। अनया रीत्या यद्यपि भवद्भिः जातिपक्षः स्वीक्रियते वर्णोपदेशे वेलनं वर्णक्रमे किन्तु एते संवृतादयः दोषाः तत्र प्राप्ताः तेषां वारणं कर्तव्यं भवति इति आक्षेप्तुः अभिप्रायः। तत्र समाधानम् उच्यते नैष दोषः गर्गादिबिदादिपाठात् संवृतादीनान्यवृत्तिर्भविष्यति। भोः संवृतादयः दोषाः अत्र न भवन्त्येव। कुतः इत्युक्ते भगवता पाणिनिना गर्गादिभ्यो यय अनुर्शानन्तर्ये बिदादिभ्यो अयम् इत्यावरीत्या सूत्राणि पठितानि। एवंशित् गौरादिभ्यश्च इत्येवं। तत्र एतेषु सूत्रेषु भगवता पाणिनिना
संवृतादिदोषरहिताः एव वर्णाः उच्चारिताः इति हेतोः पूर्वोक्तस्य आक्षेपस्य अत्र प्रसंगः एव नास्ति। अतः जातिपक्षस्य स्वीकारे नास्ति किंचित् बाधकम्। तदानीम् आक्षेप्ता आक्षिपति अस्त्यन्यत् गर्गादि बिदादि पाठे प्रयोजनम्। किम् इत्युक्ते समुदायानां साधुत्वं यथा स्यात्। अतः गर्गादि बिदादि गणे येषां शब्दानां पाठः तेषां शब्दानाम् अन्यत् प्रयोजनं वर्तते। किं प्रयोजनम् इत्युक्ते समुदायानां साधुत्वं यथा स्यात्। एतावत् एकं प्रयोजनं यदा वर्तते पुनः इदमपि प्रयोजनम् इति तत्र वक्तुं न शक्यते। नाम प्रसंगात् गर्ग इत्यादि स्थानामेव अकारादीनां दोषनिवृत्तिः कृता स्यात्, न तु गार्ग्यः इत्यादि स्थानम्। अतः संवृतादीनां प्रतिषेधः पुनः कर्तव्य एव भवति। एवं तर्हि पुनः भाष्यकारः एवं तर्हि अष्टादशधा भिन्नां निवृत्तकलादिकाम् अवर्णस्य प्रत्यापत्तिं वक्ष्यामि इति। नाम माहेश्वरसूत्रेषु अकारादयः ये वर्णाः सन्ति तत्र निवृत्तकलादिकाम् अवर्णस्य प्रत्यापत्तिं वक्ष्यामि। नाम एते सर्वेपि कलादिदोषरहिता एव इति पुनर्विधानं करोमि। सत्यं यद्यपि एतदुच्यते अथवै तर्हि अनेकमनुबन्धशतं नोच्चार्यम् इत्संज्ञा च न वक्तव्या लोपश्च न वक्तव्यः इति अत्र एकदेशी वदति। यद्यप्येतदुच्यते अथवै तर्हि अस्य अर्थः वर्णयिष्यते अनेकमनुबन्धशतं नोच्चार्यं नाम लघूपायम् अयं दर्शयति एकदेशी। इत्संज्ञा च न वक्तव्या लोपश्च न वक्तव्यः। यदनुबन्धैः क्रियते तत् कलादिभिः करिष्यते। यद्यपि इत्युक्ते यदा इत्यर्थः। इतरत्र यथा यद्यपि इत्युक्ते पक्षान्तरं प्रदर्श्यते तद् अत्र नास्ति। यदा एतत् इत्युक्ते प्रत्यापत्तिवचनम् उच्यते अभ्युपगम्यते। नाम यदा इदं प्रत्यापत्तिवचनम् अस्माभिः स्वीक्रियते अथवै तर्हि नाम तथा सति यदा प्रत्यापत्तिवचनं स्वीक्रियते तथा सति एकैकस्य अनुबन्धस्य शतशः उच्चारणम् अनावश्यकम् इति लाघवम् इति। अत्र कैयटे सुष्ठु वर्णितं यथा नाम तस्य आशयः कः इत्युक्ते कानिचन उदाहरणानि अत्र दत्तानि। अनुदात्तङ्गित आत्मनेपदम् इति सूत्रम्। अत्र अनुदात्तङ्गित् इति नोच्यते। आत्मनेपदं कदा भवति इत्युक्ते कलादात्मनेपदम् इति। नाम यस्मिन् धातौ कलः इति दोषः वर्तते तद्दोषयुक्तात् धातोः आत्मनेपदं भवति इत्येवं रीत्या उच्यते। एवं स्वरितगिदः कर्तृभिप्राये क्रियाफले इति वर्तते। अत्र स्वरितगितः इत्यपनीय तत् स्थाने ध्मातात् कर्तृगामनि क्रियाफले नाम यस्मिन् धातौ ध्मातः इत्याख्यः दोषः वर्तते तद्दोषयुक्तात् धातोः कर्तृगामनि क्रियाफले आत्मनेपदं भवति। एवम् आद्यन्तौ टकितौ नाम यत्र यत्र इत्संज्ञकविषयः आयाति टकितौ इति वर्तते तत्र आद्यन्तौ कलध्मातौ कलः आद्यवयवो भवति। एवं ध्मातः अन्तावयवो भवति इति। एवं चतुर्थ द्वितः क्त्रिः इति सूत्रं। द्वित् इति वर्तते तत्र द्वित् इति न स्वीक्रियते। अर्धकात् क्त्रिः नाम डुपचष्पाके डुक्रीकरणे इत्यत्र द्वितः क्त्रिः इति सूत्रमुक्तं। यथा कृत्रिमं पक्त्रिमम् इति तत्र द्वितः क्त्रिः इत्यत्र द्वितः इत्यपनीतस्थाने अर्धकात् क्त्रिः इति। एवं ट्वितो अथुचु इति वर्तते। ट्वित् नाम टु इति इत्संज्ञा यथा टुनदि समूर्धौ इति वर्तते। नन्दथुः
वे पथुः इति तत्र ट्वितोऽथुचु इति सूत्रे ट्वितः इत्यस्य स्थाने ग्रस्तादथुचु इति स्वीक्रियते। नाम सूक्ष्मतया विलोकयामश्चेत् अत्र क्रमेण पश्यन्तु कलः ध्वातः एवं तत्र अर्धकः ग्रस्तः इति एकैकं तत्र तत्तद्दोषयुक्तं स्वीकृत्य एतानि कार्याणि विधीयन्ते इति लाघवमस्ति इति आशयः। सिद्ध्यत्येवं सत्यं भोः किन्तु अपाणनीयं भवति। नाम इदं श्रोतुमेव सम्यक् न भवति। अपाणनीयम् इत्युक्ते पाणिनीयशास्त्रविरुद्धम् इदम् इति। कथमित्युक्ते तत्र लौकिकदृष्टान्तः वर्तते वृश्चिकभिया गृहस्य दाहः इति। गृहे कश्चन वृश्चिकः प्रविष्टः, केनचिदुपायेन सः वृश्चिकः अस्माभिः मारणीयः। वृश्चिकः मारणीयश्चेत् लघूपायः कथञ्चित् सः गृहीतव्यः, किन्तु तं लघूपायं परित्यज्य गृहस्यैव दाहः क्रियते चेत् यथा न लोकः अङ्गीकरोति तद्वत् अत्रापि अपाणनीया एषा प्रक्रिया। नाम इतः पूर्वं ये सूत्राणां यथा यथा उच्चारणं तत्सर्वम् अपाणनीयं भवति। नैव भोः यथान्यासमेव वास्तु गर्गादिबिदादिपाठेन समुदायानां साधुत्वमपि भवति, संवृतादिनिवृत्तिश्च भवति। कथम् एकेन उपायेन प्रयोजनद्वयसिद्धिः इत्युक्ते यथा आम्रास्य सिक्ताः पितरश्च प्रीणिताः इति। यथा केनचित् पुरुषेण अर्घ्यप्रदानं कर्तव्यं, तदानीम् आम्रवृक्षः तस्य गृहे अस्ति, तत्र वृक्षस्य पुरतः अर्घ्यप्रदानं क्रियते चेत् आम्राः सिक्ताः भवन्ति, तेन अर्घ्येण पितरश्च प्रीणिताः भवन्ति। नाम एकेनैव अर्घ्येण प्रयोजनद्वयं सिद्ध्यति, आम्राणां सिक्तता पितॄणां प्रीतिश्च। तद्वत् वाक्यानपि द्विष्ठानि भवन्ति। यथा श्वेतो धावति अलम्बुसानां याता इति। श्वेतो धावति इत्युक्ते श्वेतः पुरुषः धावति इति वा श्वा इतः धावति इति वा। श्वा नाम शुनकः। एवम् अलम्बुसानां कर्ता इत्यत्रापि अलम्बुसानां याता अलम्बुसानां याता अलम्बुसानां याता इत्येवं रीत्या वाक्यानपि द्विष्ठानि भवन्ति। अनन्तरम् आगमाश्च विकाराश्च प्रत्ययाः सह धातुभिः उच्चार्यन्ते ततस्तेषु नेमे प्राप्ताः कलादयः। सिद्धान्तिना प्रोक्तम् आगमाः विकाराः प्रत्ययाः धातवः इत्येवं ये ये सन्ति एते सर्वेपि उच्चार्यन्ते। कथम् इत्युक्ते विकारणम् अत्र आदेशः इत्यर्थः। आगमादीनां सर्वेषां संवृतादिदोषरहिततया पाठकरणेन न दोषः। एवञ्च मातृकापाठादेव वर्णज्ञाने सिद्धे पूर्वोक्तप्रयोजनसाधनाय वर्णसमाम्नायस्य आवश्यकता भवति। अनया रीत्या अस्य पाठस्य सारः एवं भवति। व्याकरणशब्दस्य निष्पत्तिप्रकारः, किं नाम साधुत्वं, मातृकापाठादेव सिद्धे वर्णसमाम्नायस्य आवश्यकता का इति शङ्का, तत्र त्रीणि प्रयोजनानि सन्ति इति कथनं, तत्र पुनः आक्षेपः, तत्र समाधानम्, एकदेशिनः एकं समाधानम्, एकदेशिमतस्य निराकरणम्, अनन्तरम् एकेनैव वाक्येन प्रयोजनेन्द्रिय सिद्धिरिति सदृष्टान्तनिरूपणम्, अन्ते पुनः वर्णसमाम्नायस्य प्रयोजनम् अस्त्येव। अतः मातृकापाठस्य प्रयोजनम् अन्यत्, शास्त्रे प्रवृत्त्यर्थं वर्णसमाम्नायः अवश्यं स्वीकरणीयः एव इत्येवमाद्याः अंशाः अत्र विस्तरेण विचारिताः इति शम्।